नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पश्चिमबङ्गालराज्ये विधानसभानिर्वाचने पराजिता भूतपूर्वमुख्यमन्त्री श्रीमती ममता बानर्जी स्वस्थानं न त्यजति इति प्रख्यापनस्य पश्चात्तले गुरुवारे सायङ्काले 7:30 राज्यकुलपतिना श्री RN रविमहोदयेन विधानसभा विशीर्णा अस्ति। शुक्रवारे भाजपा संघः विधानसभा अधिवेशनं कृत्वा सुवेन्दु अधिकारिणं मुख्यमन्त्रिपदे चिनोति स्म। विधानसभा निर्वाचने पराजिता अपि श्रीमती ममता बानर्जी निर्वाचने अहम् अपराजिता भवति, भाजपा संघः जनान् वञ्चयित्वा एव अधिकारे आरूढः इति उक्त्वा एव स्वस्थानं त्यक्तुं विमनः एव अवर्तत। अस्मिन् साहचर्ये एव राज्यकुलपतिः श्री RN रविमहोदयः ईदृशी निर्णया करोति स्म। भारतनाविकसेनायाः शक्तिं विडम्बनं कुर्वन् भारतराष्ट्रं तद्देशीयरीत्या विकासितस्य महेन्द्रगिरीति अत्याधुनिकी बृहती महानौका नाविकसेनायै समर्पयत्। मड्गाव् डॉक महानौका निर्माणकेन्द्रे सम्पत्स्यते समारोहे एव अस्याः समर्पणम् अभवत्। भारतनाविकसेनायाः प्रोजेक्ट् 17 इति पद्धत्याः भागभाक्त्वे निर्मितानां 7 युद्धनौकानाम् अन्तिमा नौका भवति महेन्द्रगिरीति महानौका। ओडिशा राज्यस्य महेन्द्रगिरीति पर्वतश्रेण्याः नाम एव महानौकायाः नामरूपेण कल्पितः अस्ति। शत्रूणां दृष्टिगोचरात् बहिः सञ्चरितुं शक्यते इति अस्याः नौकायाः विशेषता। 17 मासेषु एव अत्यन्तं द्रुतरीत्या एव अस्याः निर्माणं पूर्तीकृतवान् अस्ति। धन्यवादः।